प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः प्रजनने ब्रह्मा तिष्ठतो पादयोर्विष्णुस्तिष्ठतो हस्तयोर्हरस्तिष्ठतो बाह्वोरिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्यौ तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तो मूर्ध्नादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायाम् वामदेवस्तिष्ठतो पृष्ठे पिनाकी तिष्ठतो पुरतः शूली तिष्ठतो पार्श्वयोः शिवाशङ्करौ तिष्ठेताम् सर्वतो वायुस्तिष्ठतो ततो बहिः सर्वतो अग्निर्ज्वालामाला परिवृतस्तिष्ठतो सर्वे शृङ्गे सर्वा देवता यथास्थानम् तिष्ठन्तो मागुम् रक्षन्तो अस्मान् सर्वान् रक्षन्तो ॐ अग्निर्मे वाजश्रितः वाग्हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि वायुर्मे प्राणे स्थितः प्राणो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि सूर्यो मे चक्षुषि स्थितः चक्षुरहृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रगो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि आपो मे रेतसि स्थिताः रेतो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि